श्रीगुरुभ्यो नमः। दृश्यते तु इति सूत्रे पूर्वपक्षिणः खण्डनाय दृष्टान्तं प्रदर्श्य तदीयां व्याप्तिं खण्डयित्वा अनन्तरं विलक्षणत्वमिति किम् अभिप्रेतम् इति पृष्ट्वा त्रिविधः विकल्पः प्रदर्शितः अस्ति। तत्र अनुमानं वक्तव्यं वस्तुगत्या अनुमानम् उक्त्वा तत्र हेतुत्वेन इदं प्रदर्शनीयं। मया तन्नोक्तं ह्यः, अतः एवमुच्यते। इदानीं पश्यन्तु, पुनः एकवारं तत्र पङ्क्तिं पठित्वा वदामि। विलक्षणत्वेन च कारणेन ब्रह्मप्रकृतिकत्वं जगतो दूषयता किम् अशेषस्य ब्रह्मस्वभावस्य अननुवर्तनं विलक्षणत्वम् अभिप्रयेत उत यस्य कस्यचित् अथ चैतन्यस्य इति वक्तव्यम् इति विकल्पः कृतः अस्ति। तर्हि पूर्वपक्षिणां किञ्चित् अनुमानं प्रदर्श्य तत्र हेतुः वक्तव्यः। प्रपञ्चः ब्रह्मप्रकृतिको न विलक्षणत्वात् इति ब्रह्मविलक्षणत्वात् इति पूर्वपक्षिणाम् अनुमानं स्थितम् इति चिन्तयामः। प्रपञ्चः ब्रह्मप्रकृतिको न ब्रह्मविलक्षणत्वात्। इदमेव विलक्षणत्वेन च कारणेन ब्रह्मप्रकृतिकत्वं जगतो दूषयता इत्यनेन सूचितम्। इदमेव अनुमानम्। अनुमानेन प्रपञ्चस्य ब्रह्मप्रकृतिकत्वं त्वया दूष्यते। केन हेतुना? विलक्षणत्वेन हेतुना। तच्च विलक्षणत्वं किम् अभिप्रेतम् इति विकल्प्य खण्डनस्य आशयः इति वक्तव्यं। तत्र पश्यन्तु, आद्यकल्पः व्यतिरेकव्याप्तिर्न अन्वयव्याप्तिरेव अस्तु। प्रपञ्चः ब्रह्म, अत्र सामान्यमुखी व्याप्तिर्वक्तव्या आदौ। यत् एवं प्रपञ्चः ब्रह्मप्रकृतिको न ब्रह्मविलक्षणत्वात् यत् यद्विलक्षणं तत् तत्प्रकृतिकं न इति सामान्यतः सामान्यमुखी व्याप्तिः। अन्वयदृष्टान्तः एव। यथा घटः न तन्तुप्रकृतिकः, यथा घटो न तन्तुप्रकृतिकः, तद्वत् तत् कुतः तन्तुविलक्षणत्वात् इति। तथा प्रपञ्चः ब्रह्मप्रकृतिको न ब्रह्मविलक्षणत्वात् इति अनुमानं। तत्र ब्रह्मविलक्षणत्वं किम् अभिप्रेतं? किम् अशेषस्य ब्रह्मस्वभावस्य अननुवर्तनं वा उत यस्य कस्यचित् उत अथवा चैतन्यस्य इति अस्ति। अत्र अशेषस्य ब्रह्मस्वभावस्य अननुवर्तनात् इदमेव अननुवर्तनमेव विलक्षणत्वम् अभिप्रेतम् इति आद्यः पक्षः। तर्हि अशेषस्य ब्रह्मस्वभावस्य अननुवर्तनात् इति अयम् अंशः हेतुः कर्तव्यः। हेतुत्वेन कथं निर्देष्टव्यम् इत्युक्ते, प्रपञ्चः ब्रह्मप्रकृतिको न ब्रह्मवृत्ति इति न ब्रह्मधर्मवृत्ति यावत्त्वावच्छिन्नप्रतियोगिताक अभाववत्वात्। ब्रह्मधर्मवृत्ति यावत्त्वावच्छिन्नप्रतियोगिताक अभावः। अस्य अर्थः कः? यावन्तो ब्रह्मधर्माः सन्ति तेषाम् अननुवर्तमानत्वात्। ब्रह्मणि यावन्तो धर्माः भवन्ति तेषां सर्वेषाम् अनुवर्तनम् अपेक्षते, तदा एव उपादानोपादेय भावः इति वदतः आशयः कः? प्रपञ्चे यत्किञ्चित् धर्मः ब्रह्मवृत्तिधर्मः अनुवर्तयेत, परन्तु ब्रह्मवृत्ति धर्मसमुदायः समुदायत्वेन रूपेण नास्ति, समुदायो नास्ति इत्यस्य अर्थः कः? ब्रह्मवृत्तयः सर्वेपि धर्माः अनुवर्तिताः स्युः, तदा एव ब्रह्मधर्मसमुदायस्य अनुवृत्तिः इति वक्तुं शक्यते। एकस्य अभावेपि समुदायो नास्ति। अतएव तदनुसारेण हेतुः कथं प्रयोक्तव्यः? ब्रह्मनिष्ठ धर्मवृत्ति यावत्त्वावच्छिन्नप्रतियोगिताक अभावात्
इति हेतुनिर्देशः कर्तव्यः। यावत्त्वावच्छिन्नप्रतियोगितायाः अभावः अत्र वर्तते। यावन्तो धर्माः ब्रह्मणि सन्ति ते नानुवर्तन्ते इत्याशयेन आद्यकल्पः। तस्य खण्डनं किम्? अप्रयोजकत्वमित्येव। एवं नापेक्षते क्वापि तत्र प्रकृतिविकारभावं निरूपयितुं प्रकृतिनिष्ठाः यावन्तो धर्माः तेषाम् अनुवृत्तिर्नावश्यकी। लोके क्वापि न दृष्टं, तस्मात् अयं कल्पः असमीचीनः इति। अनन्तरं दृष्टान्तः सिद्धिः, तत्र दृष्टान्तो नास्ति। एवं क्वापि न दृश्यते अस्माभिः। उपादानवृत्तयः यावन्तो धर्माः उपादेये अनुवर्तन्ते इति तु क्वापि न दृश्यते। अन्ततो गत्वा पश्यन्तु, तन्तुगतं परिमाणं घटेन पटे नानुवर्तते, कपालगतं परिमाणं घटे नानुवर्तते। परिमाणान्तरं जनयतु किमपि नानुवर्तते इत्येव। वस्तुगत्या आरम्भवादिनां रीत्या किमपि नानुवर्तते, अनुवर्तनमिति नास्त्येव तत्र। आरम्भवादरीत्या किं भवति, कपालगतं रूपं रूपान्तरं जनयति, कपालगतं परिमाणं परिमाणान्तरं जनयति, एवं रीत्या वक्तव्यम्। अतः अनुवर्तनमित्युक्ते तस्यैव अत्र उपादानगतस्य धर्मस्यैव अत्र प्रतीतिः तु केनापि न वक्तुं शक्यते। केचन धर्मास्तु सजातीयधर्मान्तरं न जनयन्ति इत्यपि दृश्यते, तदपि वक्तुं शक्यते। प्रतिबन्धे सति उपादानगतः धर्मः उपादेये इदानीं रूपं न, तत्र इदमुच्यते खलु, सुरभ्यसुरभि कपालारब्धे द्रव्ये न जायते इति, सौरभमेव न जायते इत्युक्तम्। एतादृशप्रक्रिया वर्तते तेषामपि। तस्मात् उपादानगताः गुणाः उपादेये तथैव अनुवर्तन्ते इति कदापि नास्ति। आरम्भवादिनां रूपान्तरम् अथवा गुणान्तरं जनयन्ति इति तु वर्तते, तदपि सर्वत्र नास्ति। केचन गुणाः सति प्रतिबन्धे स्वसजातीयं गुणान्तरं न जनयन्ति इति वर्तते आरम्भवादे। परिणामवादेपि नियमो नास्ति। उपादानगताः सर्वेपि गुणाः उपादेये अनुवर्तन्ते इति। तत्र अनुवर्तनं नाम तस्यैव अभिव्यक्तिः, न तु नूतनस्य उत्पत्तिः। उपादानगतानां गुणानामेव तत्र अभिव्यक्तिः इति वक्तव्यम्। इदानीं परिमाणविषये बाधितम्। उपादानस्य यत् परिमाणं तदेव उपादेये अभिव्यज्यते इति वक्तुं न शक्यते। इत्येवं रीत्या अयं पक्षस्तु आद्यः पक्षः अयुक्तः। द्वितीयः पक्षः कथं वर्तते, यस्य कस्यचित् इति उपादानगतस्य यस्य कस्यचित् गुणस्य अनुवर्तिः, तर्हि यस्य कस्यापि गुणस्य अननुवर्तमानत्वात् इति हेतोः स्वरूपं भवति। पूर्वपक्षिणाम् अनुमाने हेतोः स्वरूपं तथा भविष्यति। प्रपञ्चः ब्रह्मप्रकृतिको न, ब्रह्मगतस्य यस्य कस्यापि गुणस्य प्रपञ्चे अननुवर्तमानत्वात् इति। एतत् परिष्कृत्य कथं वक्तव्यं नैयायिकभाषया इत्युक्ते, ब्रह्मधर्मवृत्ति ब्रह्मनिष्ठ ब्रह्मधर्मवृत्ति एवं ब्रह्मनिष्ठ धर्मत्वावच्छिन्नप्रतियोगिता का अभावः। ब्रह्मधर्मवृत्तिधर्मत्वं तादृशधर्मत्वावच्छिन्नप्रतियोगिताकः अभावः वर्तते इति। ब्रह्मधर्मत्वावच्छिन्नं किमपि अत्र नास्ति इत्याशयः। ब्रह्मधर्मत्वावच्छिन्नं यत्किञ्चित् यः कोऽपि धर्मः, सर्वोऽपि धर्मः ब्रह्मधर्मत्वावच्छिन्नः। ब्रह्मणि विद्यमानः एकैकोऽपि धर्मः धर्मत्वावच्छिन्नः। तर्हि धर्मत्वावच्छिन्नस्य कस्यापि अभावः इत्युक्ते ब्रह्मधर्मत्वावच्छिन्नप्रतियोगितायाः अभाववत्वात् इति भवति। इदमपि असङ्गतम् इति सिद्धान्तिना दूषणं क्रियते। यतः ब्रह्मधर्मस्य चैतन्यस्य अननुवर्तमानत्वेपि सत्त्वस्य अनुवर्तमानत्वात् अनुवर्तमानत्वात् द्वितीयोऽपि कल्पः असङ्गतः इति अस्माभिः दूषणं दत्तं। तृतीयस्तु कल्पः आसीत् चैतन्यस्य इति। तत्र परिष्कारो नावश्यकः, चैतन्याभावात् इत्येव हेतुः। प्रपञ्चः ब्रह्मप्रकृतिको न चैतन्याभावात्। ब्रह्मवृत्तिचैतन्यस्य
अननुवर्तमानत्वात् चैतन्याभावात् तत्र दृष्टान्तो नास्ति इति उक्तं। तदपि खण्डितं। तत् मया नोक्तमिति कृत्वा इदानीम् उक्तं तावदेव। अग्रे गच्छामः। ह्यः यत्र समापितं ततः अग्रे स्मृतिरपि भवति अचिन्त्याः खलु ये भावा न तांस्तर्केण योजयेदिति अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते इति च न मे विदुस्विरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः इत्येवं जातीयका। यदपि श्रवणव्यतिरेकेण मननं विदधत् शब्द एव तर्कम् अपि आदर्तव्यं दर्शयति इत्युक्तम्। पूर्वक्षिणा उक्तमासीत् तर्कनिमित्तस्य आक्षेपस्य तुल्यं स्थानं दातव्यं। तर्कनिमित्तस्य आक्षेपस्य परिहारो न कर्तव्यः इति न, तदस्माभिरपि क्रियते एव खलु। परन्तु तर्केण निर्णेतव्यम् इदं इति यदुच्यते तत्त्वनिर्णयपर्यन्तं तर्कस्य व्यापारः, साक्षात् स्वतन्त्रस्य तर्कस्य व्यापारः इष्यते इति यदि उच्यते तदयुक्तम् इति। श्रवणव्यतिरेकेण मननं विदधाति खलु, तर्हि तर्कमपि आदर्तव्यं दर्शयति इत्युक्तं खलु। सत्यं, तर्कम् आदर्तव्यं दर्शयति, परन्तु किं न अनेन विषयेण शुष्कतर्कस्य अत्र आत्मलाभः सम्भवति। शुष्कतर्कस्य अत्र आदरो नास्ति। शुष्कतर्कवशात् श्रुतिः अन्यथयितुं न शक्यते। कुत्रचित् तर्कानुसारेण श्रुतेः अर्थः अन्यथा नीयते, परन्तु शुष्कतर्कमात्रेण श्रुतेरर्थः अन्यथा नेतुं न शक्यते इति उच्यते। अनेन व्याजेन इति केन व्याजेन? श्रोतव्यो मन्तव्यः इति श्रुतिः श्रवणव्यतिरेकेण मननमपि कर्तव्यत्वेन प्रदर्शयति खलु। सत्यं, प्रदर्शयति, तावन्मात्रेण इति। अनेन विषयेण शुष्कतर्कमपि आदर्तव्यं, शुष्कतर्कोऽपि आदर्तव्यः इति श्रुतिर्वदति इति न मन्तव्यम् इति आशयः। अनेन विषयेण अनेन विषयेण शुष्कतर्कस्य अत्र आत्मलाभः सम्भवति। शुष्कतर्कस्य अत्र स्वरूपलाभः, शुष्कतर्कस्यापि स्वरूपम् आदर्तव्यम् इति न भवति। कोऽयं शुष्कतर्कः? श्रुत्यननुगृहीतस्तर्कः शुष्कतर्कः। श्रुत्यनुगृहीत एव हि अत्र तर्कः अनुभवाङ्गत्वेन आश्रीयते। अनुभवानुसारी तर्कः खलु अस्माभिः आदर्तव्यः इत्युक्तं। स तु अनुभवानुसारी भवेत्, श्रुत्यनुगुणो भवेत्, तदानीम् आद्रियते। श्रुत्यनुगृहीत एव ह्यत्र तर्कः अनुभवाङ्गत्वेन आश्रीयते इत्यस्ति पङ्क्तिः। अनुभवेन हि सन्निगृह्यते तर्कः इत्युक्तं। सत्यं, तत्र अंशद्वयम् अस्माकम् अपेक्षते तर्कस्य शुष्कत्वं वारयितुं। तर्कस्य शुष्कत्वं वारयितुम् अंशद्वयम् अपेक्षते। एकः अंशः अनुभवानुसारित्वम्, अपरः अंशः श्रुत्यनुगृहीतत्वम्। तत्र अनुभवानुसारित्वं सर्वत्र अपेक्षते। अनुभवानुसारित्वं सर्वत्र अपेक्षते। श्रुत्यनुगृहीतत्वं कुत्र इत्युक्ते श्रुत्यैकगम्ये विषये यदा तर्कं वयम् आनयामः तत्र श्रुत्यनुगृहीतत्वम् अपेक्षते। लौकिकेषु विषयेषु कदाचित् निर्णयः स्वीकर्तव्यश्चेत् तत्र श्रुत्यनुगृहीतत्वं नापेक्षते, परन्तु तत्रापि अनुभवानुसारित्वं तु अपेक्षते। अनुभवानुसारी न भवति चेत् सः तर्क एव न। परन्तु किं भवति, अस्माकं बहूनां तर्काणाम् अनुभवानुसारित्वाभावेपि अनुभवानुसारित्वम् अस्ति इति कश्चित् भ्रमः स्यात्। अत एव पूर्वपक्षिणः शिक्षणीयाः इति कृत्वैव इदानीम् अनेके तर्काः लोके प्रसिद्धाः वर्तन्ते, दार्शनिकगोष्ठ्यामपि। तत्तद्दार्शनिकानां पक्षेपि अनेके तर्काः तैस्तैः उद्भाव्यमानाः दृश्यन्ते। ते सर्वे श्रुत्वा अनुभवानुसारिण एव स्युः इति अस्माकं भ्रान्तिर्वर्तते। विचार्यमाणे एतेषु अनेके तर्काः न अनुभवानुसारिणः वर्तन्ते।
इति पश्यामः इति। तस्मात् तद्बलेन इह ब्रह्मकारणवादः प्रत्याख्यातुं न शक्यते। ब्रह्मकारणवादस्तु श्रुतिसिद्धः, जगतः मूलकारणम् इत्यत्र अन्ततो गत्वा श्रुतेरेव अभिप्रायः स्वीकर्तव्यो भवति। तर्हि तादृशश्रुत्य अनुगृहीतस्तर्कः अनुभवाङ्गत्वेन आश्रीयते, सः शुष्कतर्को न भवति। तद्भिन्नः सर्वोऽपि तर्कः शुष्कतर्को भवति इति आशयः। इदानीं श्रुत्यनुगृहीतास्तर्काः के भवन्ति? तत्र उदाहरणमुच्यते स्वप्नान्तबुद्धान्तयोरुभयोः इतरेतरव्यभिचारात् आत्मनः अनन्वागतत्वं सम्प्रसादे च प्रपञ्चपरित्यागेन सदात्मना सम्पत्त्या निष्प्रपञ्चसदात्मत्वं प्रपञ्चस्य ब्रह्मप्रभवत्वात् कार्यकारण अनन्यत्वन्यायेन ब्रह्मव्यतिरेकः इत्येवं जातीयकः। एतादृशाः तर्काः वर्तन्ते, श्रुत्या एव प्रदर्शिताः। सुवक्तस्य अर्थस्य स्फुटीकरणाय श्रुतिरेव स्वयं तर्कं प्रदर्शयति। ते तर्काः तज्जातीयाश्च अस्माभिरुद्भाव्यमानाः अन्ये तर्काः, ते सर्वे श्रुत्यनुगृहीताः भवन्ति। श्रुत्या स्वयं प्रदर्शनीयम् इत्येव नियमो नास्ति। श्रुत्या स्वयं प्रदर्शनीया अपेक्षिताः सर्वेपि तर्काः श्रुत्या एव उपदेष्टव्याः इति आग्रहं न कुर्मः, परन्तु तत् सजातीयत्वम् अपेक्षते। श्रुत्युक्त अर्थग्रहणदार्ढ्याय अस्माभिः कल्प्यमानाः तर्काः अपि श्रुत्या अनुपदिष्टाः सन्तोपि शुष्कतर्काः न भवन्ति, श्रुत्यनुगृहीताः एव भवन्ति इति विवक्षा वर्तते। तत्र उदाहरणं श्रुत्या उपदिष्टान् तर्कान् प्रथमतः दर्शयति। स्वप्नान्तबुद्धान्तयोरुभयोः इतरेतरव्यभिचारात् आत्मनः अनन्वागतत्वम्। अनन्वागतत्वं नाम अनन्वागतस्तेन भवति इत्युक्ते अस्पृष्टत्वम्, असम्बद्धत्वम् इत्यर्थः। अवस्थात्रयं वस्तुगत्या आत्मनो न वर्तते। शुद्धस्य आत्मतत्त्वस्य अवस्थात्रयशून्यत्वम्, अवस्थात्रयविशिष्टात् आत्मनः सकाशात् विलक्षणत्वम्। अवस्थात्रयविशिष्टः यः अवस्थात्रयवान् अहमर्थः, अहं पदार्थः, तदपेक्षया शुद्धम् आत्मतत्त्वं विलक्षणं वर्तते इत्येतत् निर्णीयते अवस्थात्रयपरीक्षया। स्वप्नान्तबुद्धान्तयोः जाग्रत् सुषुप्त्यादि अवस्थयोः इतरेतरव्यभिचारात्, जाग्रत् स्वप्नयोः इतरेतरव्यभिचारात् अनन्वागतत्वं। स्वप्नावस्थायां जाग्रदवस्थायां च अनुगतत्वं निर्णीयते। तत्र इदमुच्यते खलु, तत्र व्यावृत्तम् अनुवृत्तं व्यावृत्तात् भिन्नम् इति व्याप्तिरस्ति। यद् अनुवृत्तं तद् व्यावृत्तात् भिन्नं। स्वप्नावस्था व्यावर्तते, जाग्रदवस्थायां स्वप्नो नास्ति, स्वप्नावस्थायां जाग्रन्नास्ति, जाग्रदवस्था नास्ति इति कृत्वा तयोरवस्थयोरितरेतरव्यभिचारः वर्तते। आत्मा तु अवस्थाद्वय अनुगतः। तस्मात् अवस्थावान् यः वर्तते तदपेक्षया आत्मा विलक्षणः। स्वप्नावस्थावान् कश्चित् स्वप्नावस्थायां प्रतीयमानः कश्चिदस्ति, जाग्रदवस्थायां प्रतीयमानः कश्चिदस्ति, तदपेक्षया शुद्धम् आत्मतत्त्वं विलक्षणं भवति इति निर्णीयते। स्वप्नान्तबुद्धान्तयोरुभयोः इतरेतरव्यभिचारात् आत्मनः अनन्वागतत्वम् अवस्थाद्वयेन अस्पृष्टत्वं सम्प्रसादे च प्रपञ्चपरित्यागेन सदात्मना सम्पत्तेः। सम्प्रसादेन सुषुप्त्यवस्थायां प्रपञ्चपरित्यागेन सदात्मना सम्पत्तेः, केवलं सद्रूपेण अवस्थानात् निष्प्रपञ्चसदात्मत्वम्। आत्मनः प्रपञ्चसम्बन्धोऽपि वास्तविको न। यदि वास्तविकः स्यात् तर्हि स्वप्नान्तशब्दस्य सुषुप्तिः इत्यस्य अर्थः खलु। स्वप्नान्तशब्दस्य सुषुप्तिः इत्यर्थः वर्तते। बुद्धान्तशब्दस्य स्वप्नः इत्यर्थः। बुद्धान्तशब्दस्य स्वप्नः इत्यर्थः।
एवं खलु परन्तु अत्र जाग्रत् स्वप्नयोः ग्रहणम् अपेक्ष्यते पश्यामि कथं तथा लिखितम् स्वप्नान्तः जागरितस्थानः इति माण्डूक्ये एव कथितम् स्वप्नान्तेति रत्नप्रभां पश्यामि जीवस्य अवस्थावतो देहादिप्रपञ्चस्य निष्प्रपञ्चब्रह्मैक्यम् असम्भवी द्वैतग्राहि प्रमाणविरोधात् ब्रह्मणश्च अद्वितीयत्वम् अयुक्तम् इत्येवं श्रौतार्थसम्भावनायां तन्निरासाय सर्वास्वस्थासु आत्मनः अनुगतस्य व्यभिचारिणीभिरवस्थाभिः अनन्वागतत्वम् अस्पृष्टत्वम् अवस्थानां स्वाभाविकत्वे अस्तु तावदेव अग्रे विलिख्य गच्छति अयं शब्दस्तु पूर्वमेव व्याख्यातः अत एव नोच्यते इति भाति पश्यामः अस्तु विषयः अयमेव प्रपञ्चस्य ब्रह्मप्रभवत्वात् कार्यकारण अनन्यत्वन्यायेन इदानीम् अनुवर्तमानं यावृत्तात् भिन्नम् इति उच्यते तत् सम्यक् अस्ति इदानीं पृथिवीत्वापेक्षया द्रव्यत्वं भिन्नम् इति वक्तुं शक्नुमः तद्वत् अत्र कथं योजनं सम्यक् अत्र योजनम् इत्युक्ते अवस्थाद्वयसाक्षी एकः अनुवर्तते इति वक्तव्यं किल अनुवर्तते सः अवस्थाद्वयसाक्षी अवस्थावान् न अवस्थावान् न इत्युक्ते यदि जीवः अवस्थावान् सत्यं तदेव जीवः अवस्थावान् अवस्थाद्वयसाक्षी जीवः एव मया अहमर्थः इत्युक्तं सः अवस्थावान् भवतु अवस्थाद्वयसाक्षी सः न अवस्थाद्वयसाक्षी अवस्थावान् न कुतः इत्युक्ते अवस्थाद्वयसाक्षी यदि अवस्थावान् तर्हि का अवस्था तस्य वर्तते इति वक्तव्यं जाग्रदवस्थावान् वा स्वप्नावस्थावान् वा यदि जाग्रदवस्थावान् स्वप्नावस्थावांश्च इत्युच्यते तर्हि जाग्रदवस्थावान् एव सन् स्वप्नावस्थावान् भवेत् यथा अवस्थाद्वयवत्वं तस्य स्वाभाविकं चेत् जाग्रदवस्थावान् सन्नेव स्वप्नावस्थावान् कुतो नास्ति स्वप्नावस्थावान् सन्नेव जाग्रदवस्थावान् कुतो नास्ति इति वक्तव्यं परन्तु लोकानुभवस्तु विलक्षणः जाग्रदवस्थावान् यदा भवति तदा स्वप्नावस्थावान् न इति तयोः अवस्थयोः परस्परं व्यभिचारो दृश्यते एवञ्च व्यभिचरितम् अवस्थाद्वयं यदा पश्यामः तदानीम् अवस्थाद्वयवत्वं तस्य स्वाभाविकं न इति ज्ञायते एकैकावस्थावत्वमपि स्वाभाविकं न इति ज्ञायते यदि एकैकावस्थावत्वं स्वाभाविकं स्यात् यत् स्वाभाविकं तन्न अपगच्छति इति न्यायः यत् स्वाभाविको धर्मः तस्य अपगमो नेष्यते यदि जाग्रदवस्थावत्वं स्वाभाविकं स्यात् तर्हि सर्वदा तत् स्यात् तर्हि जीवस्यापि एवमेव आगतं जीवस्यापि स्वप्नदशायां जाग्रदवस्थावत्वं नास्ति जीवस्यापि अस्तु तत्र परीक्ष्यते चेत् किं भवति मया अहमर्थः इति किमर्थम् उक्तम् अहमर्थोपि अवस्थायां प्रविष्टः सः जागृत्कालीनः कश्चन अहमर्थः स्वप्नकालीनः कश्चन अहमर्थः तथा सोऽपि अवस्था किम् अवस्थान्तर्गतत्वेन रूपेण मया गृहीतः निर्दिष्टः तदर्थं तथा उक्तं सामान्यरूपेण पश्यामश्चेत् तदपि मास्तु अहमर्थस्य मध्ये योजनमेव मास्तु अवस्थाद्वयसाक्षी अवस्थाद्वयं वा अवस्थात्रयं वा त्रयसाक्षी साक्षी आत्मा एकः सः एकश्चेदेव अनुगतो भवति अनुगतश्चेत् तत्र प्रत्येकया अवस्थयापि सम्बद्धो न भवति सम्बद्धश्चेत् तत्र कया अवस्थया इति वक्तव्यं वस्तुतः सम्बद्धश्चेत् सा अवस्था तस्य स्वभावश्चेत् का अवस्था स्वभावः इति वक्तव्यं यः स्वभावत्वेन वर्ण्यते सः सर्वदा भवेत् एकापि अवस्था सर्वदा नास्ति तर्हि अस्य स्वरूपं तु ततो विलक्षणमेव इति निर्णीयते इति तावदेव इदानीं विवक्षितम् अयं तर्कः
अवस्थावत् नाम अवस्थावत् प्रतियोगिताकभेदः उच्यते इति अस्तु अवस्थावान् न इत्येव तर्हि अवस्था प्रतीयते खलु अवस्था तर्हि कस्य अन्तःकरणस्य इति न वक्तव्यम् अवस्था आत्मन्येव प्रतीयते प्रतीयमाना सा अवस्था पारमार्थिकसम्बन्धेन न प्रतीयते पारमार्थिकी न इति निर्णीयते तावदेव अवस्थासम्बन्धस्तु वास्तविको न मयि एव अवस्थासम्बन्धः प्रतीयते नास्ति इति न प्रतीयमानोऽपि अवस्थासम्बन्धः आरोपितः इति निश्चीयते एवमेव तावदेव अयं तर्कः एवं सम्प्रसादे सुषुप्त्यवस्थायां प्रपञ्चपरित्यागेन सदात्मना सम्पत्तेः निष्प्रपञ्च सदात्मत्वम् आत्मनः प्रपञ्चसम्बन्धोऽपि वास्तविको न इति सुषुप्त्यवस्थां दृष्ट्वा निर्णयं करिष्यामः इति प्रपञ्चस्य ब्रह्मप्रभवत्वात् कार्यकारण अनन्यत्वन्यायेन ब्रह्म अव्यतिरेकः कार्यकारण अनन्यत्वन्यायः अग्रे आरम्भणाधिकरणे वक्ष्यमाणेन तेन न्यायेन ब्रह्माव्यतिरेकः प्रपञ्चस्य इत्येवं जातीयकः तर्कः आद्रियते सः शुष्कतर्कः इति नोच्यते तर्काप्रतिष्ठानात् इति च केवलस्य तर्कस्य विप्रलम्भकत्वं दर्शयिष्यति अस्मिन्नेव अधिकरणे अन्तिमसूत्रे तर्काप्रतिष्ठानादप्यन्यथानुमेयमिति चेत् एवमपि अविमोक्षप्रसङ्गः इत्यत्र केवलस्य तर्कस्य विप्रलम्भकत्वं दर्शयिष्यति केवलः तर्कः विप्रलम्भको नाम वञ्चकः अस्मान् वञ्चयति सः तर्कः तत्त्वनिर्धारणात् प्रत्यावयिष्यति इति केवलस्य तर्कस्य दूरीकरणाय सूत्रं वर्तते अग्रे योऽपि चेतनकारणश्रवणबलेनैव समस्तस्य जगतश्चेतनताम् उत्प्रेक्षेत तस्यापि विज्ञानञ्चाविज्ञानञ्च इति चेतन अचेतनविभागश्रवणं विभावन अविभावनाभ्यां चैतन्यस्य शक्यते एव योजयितुं परस्य तु इदमपि विभागश्रवणं न युज्यते कथं परमकारणस्य ह्यत्र समस्तजगदात्मना समवस्थानं श्राव्यते विज्ञानञ्चाविज्ञानं चाभवत् इति तत्र यथा चेतनस्य अचेतनभावो नोपपद्यते विलक्षणत्वात् एवम् अचेतनस्यापि चेतनभावो नोपपद्यते प्रत्युक्तत्वात् तु विलक्षणत्वस्य यथाश्रुत्येव चेतनं कारणं गृहीतव्यं भवति इति एकः विषयः तत्र किमुच्यते इति पश्यन्तु पूर्वपक्षकाले कश्चित् एकदेशी सिद्धान्त्यैकदेशी आगतः समस्तस्य जगतः चेतनत्वं वदिष्यामि तथा च वैलक्षण्यं परिहरिष्यामि तथा च ब्रह्मकारणतावादं समर्थयिष्यामि इति कथयन् कश्चित् एकदेशी आगतः तस्य मतम् अस्माभिः स्वीकृतं वा इत्युक्ते न स्वीकृतं कुतः न स्वीकृतम् इत्युक्ते श्रुतिविरुद्धत्वादेव विज्ञानञ्चाविज्ञानञ्च इति विभागश्रवणं श्रुत्यैव क्रियमाणं विभागश्रवणम् उपरुध्येत तस्मात् समस्तं जगत् चेतनमेव भवतु इति वक्तुं न शक्यते इति सः एकदेशीपक्षः खण्डितः इदानीं भाष्यकाराः किं वदन्ति कृत्वा चिन्तया तमपि पक्षं स्वीकुर्मः प्रौढिवादेन इत्युच्यते खलु कृत्वा चिन्ता अथवा प्रौढिवादः प्रौढ्या तमपि पक्षं वयं स्वीकुर्मः कथञ्चित् विज्ञानञ्च इत्यत्रापि भवता पृष्टं खलु तद्व्याख्यानकाले तद्वदेव योजयिष्यामः विज्ञानञ्चाविज्ञानञ्च इति विभागश्रवणं कथम् उपपद्यते इत्युक्ते विज्ञानं नाम विज्ञानवत् अविज्ञानं विज्ञानशून्यं जडं जडचेतनविभागः लोके अस्ति खलु इत्युक्ते श्रुत्या एव उच्यते किल इत्युक्ते तत्रापि श्रुतेः गौणार्थं कल्पयित्वा अविज्ञानमित्यस्य अनभिव्यक्तविज्ञानम् इत्यर्थं स्वीकुर्मः अनभिव्यक्तं विज्ञानं यस्य तत् घटादेः एवञ्च अस्याः अपि श्रुतेः गौणार्थम् अङ्गीकृत्य लोके घटादीनाम् अनभिव्यक्तचैतन्यं वर्तते इत्यङ्गीकृत्य विलक्षणत्वं परिह्रियेत परिहरिष्यामः
तथा परिहर्तुं शक्यते वा? अस्तु, तथैव परिहारो भवतु इति वयम् अङ्गीकुर्मः इत्युक्ते अङ्गीकुर्मः इत्यर्थो न। जल्पकथायां परपक्षनिराकरणाय इदमपि स्वीकुर्मः। अस्तु गत्या तथा स्वीकर्तव्यमिति आशयो न भाष्यकाराणां। जल्पकथायां परस्य खण्डनाय इदमपि वयम् अभ्युपगच्छेम। किमर्थमुच्यते? साङ्ख्येन तु इदमपि वक्तुं न शक्यते इति। मया तु साङ्ख्यस्य तव जयाय विज्ञानञ्च अविज्ञानञ्च इति श्रुतेरपि गौणार्थं स्वीकृत्य अभिव्यक्त अनभिव्यक्तभेदेन जडचेतनविभागं लोके व्यवस्थाप्य कथञ्चित् ब्रह्मकारणतावादं व्यवस्थापयितुं शक्येतापि त्वया तदपि न शक्यते इति वक्तुम् अयं भागः। एवं गौणार्थं प्रकल्प्यापि त्वया त्वदीयप्रक्रियानुसारं किमपि कल्पयितुं न शक्यते। जडचेतनविभागः उपपादयितुं न शक्यते इति वक्तव्यमस्ति। ज्ञायते खलु? पुनः पठामि। योऽपि चेतनकारणश्रवणबलेनैव समस्तस्य जगतश्चेतनताम् उत्प्रेक्षेत कश्चिदेकदेशी तस्यापि, तर्हि विज्ञानञ्च अविज्ञानञ्च इति कथम् इति पृष्टे तस्य उत्तरमुच्यते। तस्यापि विज्ञानञ्च अविज्ञानञ्च इति चेतनाचेतनविभागश्रवणं विभावन अविभावनाभ्यां चैतन्यस्य शक्यते एव योजयितुम्। अपेक्षते चेत् शक्यते विभावन अविभावनाभ्यां, स्पष्टत्व अस्पष्टत्वाभ्याम् इति। स्पष्टविज्ञानाः केचित् पदार्थाः, अस्पष्टविज्ञानाश्च अन्ये इत्येवं चैतन्यस्य शक्यते एव योजयितुम्। इदानीम् इदमपि प्रष्टुं शक्यते उपरि। एवं यदि अस्पष्टत्वम् अनभिव्यक्तचैतन्यम् आदाय योजनं क्रियते तदपि युज्यते वा इति प्रष्टुं शक्यते उपरि तर्कः। यतः ब्रह्म तु स्पष्टविज्ञानं वस्तु, ततः जायमानः घटादिः अस्पष्टविज्ञानः इति उपपादनीयम्। एतत् शक्यते वा? लोके उद्भूतरूपवत् वस्तुनः सकाशात् जायमानम् अनुद्भूतरूपम् इति भवति वा? अनुद्भूतरूपवत् वस्तुनः सकाशात् जायमानं कार्यम् उद्भूतरूपवत् इति कदाचित् दृश्यते, तद्वर्तते। परन्तु उद्भूतरूपस्य कारणस्य सकाशात् जायमानं कार्यम् अनुद्भूतरूपम् इति भवति वा? तद्वत् किल इदं जायमान् भवता उच्यते इति चेत् तथा न। लोके तदपि दृश्यते। इदानीं अवयविनः नाशात् किं भावः जायते तत्र किमुच्यते? अवयविनः नाशात् क्षणं तिष्ठतु, अहं पूरयामि। अहं समापयामि क्षणम्। उद्भूतरूपवत् कारणात् अनुद्भूतरूपं वस्तु जायते वा? जायते। उद्भूतरूपवत् अग्नेः सकाशात् यदा अनुद्भूतरूपः अग्निः जायते तद् उदाहर्तव्यं। कुत्र अस्ति इत्युक्ते जलं क्वथनकाले तत्र दहनावयवः, उद्भूतरूपवत् दहनावयवात् अनुद्भूतरूपं दहनः जायते जले। क्वथिते जले अग्निरस्ति, तस्य रूपं न दृश्यते। अयम् अग्निः कस्मादागतः इत्युक्ते उद्भूतरूपस्य ज्वालात्मकस्य वह्नेः सकाशात् आगतः अयम्। एतत् सर्वं लोके दृश्यते। तस्मात् उद्भूतरूपात् अवयवात् जायमानः अवयवी उद्भूतरूप एव भवति इति नियमो नास्ति। तद्वदेव उद्भूतचैतन्यात् ब्रह्मणः सकाशात् जायमानः घटादिः अनुद्भूतचैतन्यः इति कल्प्यताम्। एवञ्च घटेपि अनुद्भूतं चैतन्यमस्ति इति कल्प्यताम्। किं तत्र प्रमाणम् इति पृष्टे घटः प्रकाशते इति प्रतीतिरेव प्रमाणम् इति उदाह्रियताम्।
किमर्थमुच्यते केवलं तर्केण किञ्चित् व्यवस्थाप्यते चेत् इत्थमपि शक्यं व्यवस्थापयितुम् इति प्रदर्शनाय। त्वया तु केवलेन तर्केण त्वं मां जेतुमिच्छसि। यद्येवं तर्हि अहमपि केवलेन तर्केण त्वां जेतुं शक्ष्यामि इति प्रदर्शयति। परन्तु इदमपि अनेन तर्केणापि मया एव व्यवस्थापनं कर्तुं शक्यते, त्वया न शक्यते इति वदति। परस्य तु इदमपि विभागश्रवणं न युज्यते। विज्ञानं च अविज्ञानं च इति विभागश्रवणं विभावना अविभावनाभ्यां व्यवस्थापनीयं चेत् मया शक्यते, कथञ्चित् शक्यते, त्वया न शक्यते साङ्ख्येन। परस्य इत्युक्ते साङ्ख्यस्य, परस्य तु इदमपि विभागश्रवणं न युज्यते। कथं परमकारणस्य ह्यत्र समस्तजगदात्मना समवस्थानं श्राव्यते विज्ञानं च अविज्ञानं च अभवत् इति। परमकारणं किञ्चित् वस्तु समस्तजगदात्मना तिष्ठति, तत्र लोके जगति कश्चित् विभागो वर्तते, विज्ञानं च अविज्ञानं च इति श्रुत्या उच्यते इति वक्तव्यम्। इदं साङ्ख्येन कथं योजनीयं पश्यन्तु। साङ्ख्यस्तु स्वप्रक्रियानुसारेण इमां श्रुतिं योजयति इति मन्यताम्। तर्हि सः कथं योजयेत्? समस्तजगत्कारणं तस्य मते किमस्ति? अचेतनप्रधानं। तर्हि एकमेव अचेतनप्रधानं समस्तजगदात्मना अवतिष्ठते। कथम् अवतिष्ठते? विज्ञान अविज्ञानभावेन इति वक्तव्यं। तर्हि समस्तं जगदपि वस्तुगत्या जडमेव, एवं खलु वक्तव्यं। समस्तं जगत् चेतनमेव इति तस्य विपरीतं वक्तव्यं त्वया। ब्रह्मणः चेतनस्य सकाशात् उत्पन्नं समस्तं जगत् चेतनमेव इतिवत् त्वया यदि कल्पनीयं तर्हि कथं कल्पनीयम्? अचेतनस्य प्रधानस्य सकाशात् उत्पन्नं समस्तं जगत् जडमेव। तस्मिन् प्रपञ्चे जडप्रपञ्चे विज्ञानं च अविज्ञानं च इति श्रुत्युक्तः भेदः प्रदर्शनीयः। तत्र कथम् इत्युक्ते समस्तं जगत् यद्यपि जडमेव तथापि कुत्रचित् जडत्वम् अभिव्यक्तं, कुत्रचित् जडत्वम् अनभिव्यक्तम् इति अभिव्यक्ति अनभिव्यक्तिभ्यां भेदप्रदर्शनीयः। अन्यथा श्रुत्यर्थः त्वया उपपादयितुं न शक्येत। परन्तु इत्थं त्वया वक्तुं न शक्यते। कुतः? अचेतनप्रधानात् उत्पन्नत्वेन उच्यमानं यत् जगत् तत् सर्वत्रापि तस्मिन् जडत्वम् अभिव्यक्तमेव अस्ति। अनभिव्यक्तजडत्वं जडत्ववत् किञ्चित् तथा अस्ति वा? तथा नैव उपपादयितुं शक्यते। सर्वत्र जडत्वस्य सम्यक् अभिव्यक्तत्वात्। किं? ज्ञानाकारेण परिणममाना अन्तःकरणवृत्तिः ददात्मिका, किन्तु ज्ञानमिति व्यवह्रियमाणा च दृश्यते। तत्रापि पृथक् परीक्ष्यते चेत् जडत्वम् अभिव्यक्तमेव। परीक्षायां भवति। आम्, अपरीक्षितदशायां न परीक्षादशायां वक्तव्यं खलु। परीक्षादशायामपि वक्तव्यम् अनभिव्यक्तत्वम्। अस्माभिरपि परीक्षादशायामेव उच्यते। अस्माभिः परीक्षादशामपि आनीयैव अयं विभागः प्रदर्शितः। अस्माभिर्नाम एकदेशी पूर्वपक्षिणा, पूर्वपक्षीये सिद्धान्ते एकदेशिना विभावना अविभावनाभ्यां यदा व्यवस्था कृता तदा परीक्षां कृत्वा एव इदानीं शरीरम् इत्यस्ति। शरीरम् आत्मनसकाशात् भिन्नमेव। शरीरस्य आत्मनसकाशात् भिन्नत्वं स्वीकृत्यापि तत्र चैतन्यम् अभिव्यक्तं, चैतन्यम् अस्पष्टं। सत्यं तदेव। शरीरं स्वीकुर्मः, सिद्धान्तरीत्या शरीरं स्वीकुर्मः। शरीरम् इदानीं चेतनं वा अचेतनं वा इति सन्दिह्यमानमस्ति। तत्र यदा परीक्षा क्रियते तदानीं तत्र चैतन्यम् अनभिव्यक्तं वर्तते, जडत्वम् अभिव्यक्तं वर्तते। तथा योजनीयं वा? एवमेव परीक्षादशायामेव वक्तव्यं। सिद्धान्तिना विज्ञानशब्देन किं स्वीकर्तव्यम् इति द्रष्टव्यम् इति चिन्तितवन्तः। जीवः एव स्वीकर्तव्यः इति। जीवस्य तु सृष्टेषु अन्तर्भावो नास्ति खलु। समस्तं जगत्
इति यदा उच्यते सृष्टप्रपञ्चे द्रष्टव्यं जडचेतनविभागः सम्यक् न जातं वा? भवता किमुच्यते परीक्षादशायां यद्यपि अन्तःकरणवृत्तेः जडत्वं स्पष्टं परन्तु अपरीक्षितदशायाम् अन्तःकरणवृत्तेः चेतनत्वमेव अस्ति इति उच्यते वा? सत्यं तथैव। तर्हि किमायातं तस्यापि एवम् उपपादयितुं शक्यते इति आयातं वा? अस्माभिः यथा उपपाद्यते तथा तस्य न उपपादयितुं शक्यते इति योजनीयं। पङ्क्तिः तथा योजनीया अस्ति। पश्यामि, किञ्चित् आलोचयामि। तत्र यथा चेतनस्य अचेतनभावो नोपपद्यते विलक्षणत्वात् एवम् अचेतनस्यापि चेतनभावो नोपपद्यते। अस्तु, तत् किञ्चित् पुनः विचारयामि। अग्रे पठामि इदानीं, यथा समयः गच्छति। असदिति चेन्न प्रतिषेधमात्रत्वात्। अग्रिमं सूत्रं, यदि चेतनं शुद्धं शब्दादिहीनं न ब्रह्म तद्विपरीतस्य अचेतनस्य अशुद्धस्य शब्दादिमतश्च कार्यस्य कारणमिष्येत असत् तर्हि कार्यं प्रागुत्पत्तेः इति प्रसज्येत। अनिष्टं चैतत् वादिनस्तव इति चेत् इति पर्यन्तं पूर्वपक्षः। पुनः असदिति चेन्न इति सूत्रं। तत्र यदि चेतनं निर्गुणं शब्दादिहीनं ब्रह्म प्रपञ्चस्य उपादानम् इति उच्येत तर्हि असत्कार्यवादः प्रसज्येत इति। असत्कार्यवादप्रसक्तिः स्यात् इति प्रश्नः क्रियते असदिति चेत् न इत्यस्य। यदि चेतनं शुद्धं शब्दादिहीनं च ब्रह्म तद्विपरीतस्य अचेतनस्य अशुद्धस्य शब्दादिमतश्च कार्यस्य कारणम् इष्येत। शब्दादिहीनं ब्रह्म निर्गुणं ब्रह्म यदि प्रपञ्चस्य कारणं गुणरहितं निर्गुणमित्यर्थः। गुणरहितं ब्रह्म यदि सगुणस्य शब्दादिमतः कार्यस्य कारणम् इति उच्येत असत् तर्हि कार्यं प्रागुत्पत्तेः इति प्रसज्येत। उत्पत्तेः पूर्वं कार्यम् असत् इत्येव असत्कार्यवादः आपद्येत। यतोहि कारणतादात्म्येन तिष्ठति उत्पत्तेः पूर्वमिति वक्तव्यं। तत्र कार्यपदार्थे यद्यद् अभिव्यक्तं वर्तते तत्सर्वं कारणेपि सूक्ष्मरूपेण अस्ति इति वक्तव्यम्। एवञ्च तादृशेन कारणेन तादात्म्येन विद्यमानं कार्यं ततः कारकसामग्रीबलात् बहिरागच्छति नाम अभिव्यक्तनामरूपम् उत्पद्यते इति वक्तव्यं। तदा सत्कार्यवादस्य समर्थनं कृतं स्यात्। इदानीं निर्गुणस्य ब्रह्मणसकाशात् शब्दादिमत् प्रपञ्चः उत्पद्यते इति यदि उच्येत तर्हि असत्कार्यवाद एव त्वया निरूपितः स्यात् इति प्रश्नः। असत् तर्हि कार्यं प्रागुत्पत्तेः इति प्रसज्येत। अनिष्टं चैतत् सत्कार्यवादिनः तव इति चेत् नैष दोषः प्रतिषेधमात्रत्वात्। प्रतिषेधमात्रं हि इदं च न अस्य प्रतिषेधस्य प्रतिषेध्यमस्ति इति। सूत्रार्थं पश्यन्तु। असदिति चेन्न प्रतिषेधमात्रत्वात् इति। अस्य प्रतिषेधस्य प्रतिषेध्यं नास्ति इत्यर्थः। प्रतिषेधस्य प्रतिषेध्यं नास्ति इत्युक्ते किम् इति चेत् प्रतिषेधो व्यर्थः स्यात् इति। एवम् आपादनमेव कर्तुं न शक्यते इति उच्यते। असत् स्यात् कथं भवता प्रतिषेधः कर्तव्यः? यदि शब्दादिहीनात् ब्रह्मणः सकाशात् शब्दादिमत् कार्यं जगत् उत्पद्येत तर्हि उत्पत्तेः पूर्वम् अयं प्रपञ्चः
असन् स्यात् इदं जगत् असत् स्यात् इत्येवं त्वया आपादनं कर्तव्यम्। अस्य आपादनस्य आपाद्यं किमपि नास्ति। असत् स्यात् इत्येवम् आपादनं न सम्भवति। असत् स्यात् इति सत्त्वप्रतिषेधः। सत्त्वप्रतिषेधः खलु कर्तव्यः। उत्पत्तेः पूर्वं प्रपञ्चः सन् न स्यात् इति सत्त्वप्रतिषेधः अयं कर्तव्यः अस्ति। अयं सत्त्वप्रतिषेधः निरर्थको भवति इत्यर्थः। कथमिति उच्यते। प्रतिषेधमात्रं हि इदं नास्य प्रतिषेधस्य प्रतिषेध्यमस्ति। एवं न ह्ययं प्रतिषेधः प्रागुत्पत्तेः सत्त्वं कार्यस्य प्रतिषेधुं शक्नोति। तस्यैव व्याख्यानम्। अस्य प्रतिषेधस्य प्रतिषेध्यं नास्ति इति यदुक्तं तद् व्याख्यानं करोति। तस्य न ह्ययं प्रतिषेधः प्रागुत्पत्तेः सत्त्वं कार्यस्य प्रतिषेद्धुं शक्नोति। अयं प्रतिषेधः उत्पत्तेः प्राक् कार्यस्य सत्त्वं प्रतिषेद्धुं न प्रभवति इत्यर्थः। कथं? यथैव हि इदानीमपि इदं कार्यं कारणात्मना सत् एवं प्रागुत्पत्तेरपि इति गम्यते। एवं खलु सत्कार्यवादः व्यवस्थाप्यते। यथैव इदानीमपि इदं कार्यं कारणात्मना सत् एवं प्रागुत्पत्तेरपि इति गम्यते। कार्यपदार्थः इदानीं कारणतादात्म्येन नास्ति वा? इदानीमपि कारणतादात्म्येनैव अस्ति। यथा इदानीमपि इदं कार्यं कारणात्मना सत्, कारणात्मना सद्रूपं, कारणात्मना सत् वर्तते, कारणतादात्म्यापन्नं वर्तते। तथा उत्पत्तेः प्रागपि तथैव इति खलु व्यवस्थापनीयं। न हि इदानीमपि इदं कार्यं कारणात्मानम् अन्तरेण स्वतन्त्रमेव अस्ति। कारणस्वरूपं विहाय इदानीमपि इदं कार्यं स्वतन्त्रं तिष्ठति वा? तर्हि सृष्टेः पूर्वम् इति किमर्थं गन्तव्यम्? इदानीमपि अयं प्रतिषेधः कर्तव्यः। यदि क्रियेत तर्हि इदानीमपि निर्गुण आत्मतादात्म्येन कथं तिष्ठति इति प्रष्टव्यं। यदि इदानीं तिष्ठेत् तर्हि उत्पत्तेः प्रागपि स्थातुं शक्नोति। एवमेव खलु प्रष्टव्यं। यदि पृच्छति तर्हि सत्कार्यवाद आदमादाय पृच्छति तर्हि इदानीं संसारदशायामेव अभिव्यक्ति नामरूपात्मना अभिव्यक्तिदशायामेव प्रश्नः कर्तव्यः। सगुणमिदं जगत्, शब्दादिमत् इदं जगत् इदानीमपि कथं शब्दादिशून्येन ब्रह्मणा सह तादात्म्येन स्थातुमर्हति इति प्रष्टव्यम्। यथैव हि इदानीमपि इदं कार्यं कारणात्मना सत् एवं प्रागुत्पत्तेरपि। यदि इदानीं सम्भवति तर्हि उत्पत्तेः प्रागपि सम्भवति। यदि इदानीं न सम्भवति तर्हि उत्पत्तेः प्रागपि सम्भवति। पश्यन्तु, सत्कार्यवादस्य निरूपणप्रक्रिया कथमस्ति। इदानीं कार्यं यत् तादात्म्यापन्नं वर्तते तत् तादात्म्यम् उत्पत्तेः प्रागपि अस्ति इति एवं सत्कार्यवादस्य निरूपणक्रिया क्रमः। तर्हि इदानीं यदि स्थातुमर्हति तर्हि पूर्वमेव स्थातुमर्हति इति निर्णयः क्रियते। इदानीमपि यदि स्थातुं नार्हति तर्हि पूर्वमपि स्थातुं नार्हति। घटः स्थितिदशायां तन्तुतादात्म्येन स्थातुं नार्हति इति कृत्वा उत्पत्तेः पूर्वमपि तन्तुतादात्म्येन न तिष्ठति इति कृत्वा तन्तुः घटस्य उपादानकारणं न भवति। मृत्तादात्म्येन इदानीं तिष्ठति तर्हि उत्पत्तेः पूर्वमपि तिष्ठति। तस्मात् मृत् घटस्य उपादानकारणं भवति। तर्हि इदानीं प्रपञ्चः नाम इदानीं मायोपहितचैतन्ये चैतन्यतादात्म्येन तिष्ठति खलु। तर्हि उत्पत्तेः प्रागपि तादृशचैतन्ये तिष्ठतु, कः क्लेशः? तत्र कोऽपि क्लेशो तिष्ठति इति किमर्थं वक्तव्यं? कोऽपि क्लेशो नास्ति, परन्तु माया इति पदार्थः एव एतावत्पर्यन्तं न चिन्तितः। पश्यतु, माया इति पदार्थः एतावता न इव आनीतः अस्माभिः। वस्तुगत्या अस्य वास्तविकं समाधानं किं वक्तव्यम्? एतत् सर्वं शब्दादिकं सर्वं मायायां परिणामिकारणे सूक्ष्मरूपेण तिष्ठति इत्युक्त्वा झटिति समाधातुं शक्यते अस्माभिः। वेदान्तप्रक्रियाम् आलोच्य यदि समाधानं वक्तव्यं
तर्हि मायोपहितचैतन्यं तिष्ठति सा च माया त्रिगुणात्मिका वर्तते तत्र सर्वं सूक्ष्मरूपेण स्थातुमर्हति इत्युक्त्वा अस्य प्रश्नस्य सुलभतया परिहारः कर्तुं शक्यते। एवं स्थितेपि तं परिहारं किमर्थं न वदति इति वक्तव्यम्। इदं मया पूर्वमपि उक्तं। प्रपञ्चस्य मिथ्यात्वम् आलोच्य समाधानं विवर्तकारणमेव ब्रह्म इत्यालोच्य समाधानम् इदं सर्वम् इदानीं न क्रियते, तत्सर्वं पश्चात्। मुख्यसिद्धान्तम् अनुद्घाट्यैव इदानीं पूर्वपक्षी निराक्रियते। निराकरणक्रमः अन्यादृशः। अन्यथा अस्माकं झटिति समाधानं वक्तव्यं तथा तदनुक्त्वा एव किमर्थं क्रियते इत्युक्ते माया इत्यादिकं मायोपहितं ब्रह्मैव कारणं माया च त्रिगुणात्मिका इत्यादि सिद्धान्तम् अनुद्घाट्यैव अस्माभिः तर्कः प्रतिरोद्धव्यः प्रथमतः। तदर्थं यत्नः क्रियते। तत् शक्यते प्रतिरोद्धुमिति। भवता आपादनं सम्यक् भवति चेदेव खलु समाधानं वक्तव्यम्। आपादनमेव समीचीनं नास्ति इति उच्यते। यतोहि सत्कार्यवादः कथम् आनेतव्यः? सत्कार्यवादम् आदाय प्रश्नश्चेत् यादृशेन कारणेन तादात्म्यापन्नं सत् कार्यम् उत्पत्तेः पूर्वं तिष्ठति तादृशेनैव कारणेन तादात्म्यापन्नं सत् उत्पत्त्यनन्तरमपि तिष्ठति स्थितिदशायामपि तिष्ठति इति वक्तव्यम्। तत्रापि स्थितिदशायां यत्तादात्म्यापन्नं तिष्ठति तत्तादात्म्यापन्नमेव तत्र किम् उत्पत्तेः पूर्वमपि तिष्ठति इत्युक्त्वा सत्कार्यवादः आनेतव्यः। तर्हि सत्कार्यवादमादाय प्रश्नं यः करोति तेन एवं प्रष्टव्यम्। इदानीं ब्रह्मतादात्म्येन खलु प्रपञ्चस्तिष्ठति, तेन तच्च ब्रह्म यदि निर्गुणं स्यात् तर्हि उत्पत्तेः पूर्वं कथं तेन तत्तादात्म्येन तिष्ठेत् इति प्रष्टव्यम्। तत् कथं प्रष्टुं शक्यते? एवम् आपादनं न सम्भवति। इदानीं यदि स्थातुं शक्नोति तर्हि पूर्वमपि स्थातुं शक्नोति। पश्यन्तु, अत्र पङ्क्तिं पठित्वा वदामि। यथैव हि इदानीमपि इदं कार्यं कारणात्मना सत् एवं प्रागुत्पत्तेरपि इति गम्यते। न हि इदानीमपि इदं कार्यं कारणात्मानम् अन्तरेण स्वतन्त्रमेव अस्ति। इदानीमपि स्वतन्त्रं नास्ति खलु, कारणतादात्म्यापन्नमेव इदानीमपि अस्ति। एवम् इत्युक्ते एवं आपादनं करोति यदि पूर्वपक्षी तर्हि सः प्रष्टव्यः, इदानीं जगत् किमात्मकम् इति। ब्रह्मात्मकम् इति समाधानं चेत् उत्पत्तेः पूर्वमपि तथैव भवतु। यथैव हि इदानीमपि इदं कार्यं कारणात्मना सत् एवं उत्पत्तेरपि इति गम्यते। न हि इदानीमपि इदं कार्यं कारणात्मानम् अन्तरेण स्वतन्त्रमेव अस्ति। सर्वं तं पराधात् यो अन्यत्र आत्मनः सर्वं वेद इत्यादि श्रवणात्। कारणात्मना तु सत्वं कार्यस्य प्रागुत्पत्तेर अविशिष्टं। तर्हि कारणात्मना पूर्वपक्षिणा अचेतनप्रधानात्मकत्वं स्वीक्रियते। नाम कारणम् अचेतनप्रधानमेव। एवम् इदानीमपि अचेतनप्रधाने तादात्म्येन तिष्ठति, उत्पत्तेः प्रागपि तत्र सूक्ष्मरूपेण तिष्ठति। तस्य क्लेशः एव नास्ति। एवं समाधातुं शक्यते खलु इति पूर्वपक्षिणः क्लेशो नास्ति। सम्यक्, पूर्वपक्षिणः क्लेशो नास्ति, सिद्धान्तिनस्तु क्लेशो वर्तते इति मत्वा पृच्छति। सिद्धान्तिनस्तु क्लेशो वर्तते इति पृच्छति। तत्र एतावन्मात्रं सृष्टेः उत्तरमपि निर्गुणब्रह्मणि तादात्म्येन कार्यं तिष्ठति इति तेन नाङ्गीकृतं। तर्हि सिद्धान्तेन एवम् उत्तरं वक्तुं शक्यते यदि अङ्गीकृतं स्यात्। अङ्गीकृतं खलु। पूर्वपक्षिणा तु त्रिगुणात्मकमेव अचेतनप्रधानं सर्वस्य उपादानमिति अङ्गीकृतं। तत् तादात्म्येन पूर्वमपि स्थातुं शक्नोति, इदानीमपि स्थातुं शक्नोति इति तेन अङ्गीक्रियते। सिद्धान्तिनाम् उपरि प्रश्नः कृतः, उत्पत्तेः पूर्वं कथं ब्रह्मात्मना स्थातुं शक्नोति? शब्दादिहीनं किल ब्रह्म इति। अत्र किं पृच्छति सिद्धान्ती? कथं वयं सूत्रकारः कथं खण्डयति पूर्वपक्षिणम् इत्युक्ते आदौ इदं पृच्छति, उत्पत्तेः पूर्वं गत्वा किमर्थं भवता प्रश्नः क्रियते? तावदेव। सर्वात्मना समाधानम् उक्तमिति न। उत्पत्तेः प्राग् गत्वा किमर्थं प्रश्नः कर्तव्यः? शब्दादिहीनं ब्रह्म तावदेव जातम्। तदपेक्षया अधिकं प्रष्टव्यमस्ति, किञ्चिदेव पृष्टम् इति। एवम्
किञ्चिदेव पृष्टमिति वदतु इदानीं स्थितिकाले कथमिति पृच्छा तथा उत्पत्तेः पूर्वं कथं तिष्ठति इति किमर्थं पृष्टव्यम् इदानीमपि इदं स्वतन्त्रसत्ताकं नास्ति किल कारणतादात्म्येनैव तिष्ठति तर्हि निर्गुणब्रह्मतादात्म्येन इदानीं स्थातुं यदि शक्नोति तर्हि उत्पत्तेः पूर्वमपि शक्नुयात् इति तावदेव इदानीं ग्रन्थः तावदेव गतः तावानेव सर्वं तं परादात् योऽन्यत्र आत्मनः सर्वं वेद इत्यादि श्रवणात् कारणात्मना तु सत्त्वं कार्यस्य प्रागुत्पत्तेः अविशिष्टं कार्यस्य उत्पत्तेः पूर्वमपि सत्त्वं कारणात्मना एव उत्पत्त्यनन्तरमपि सत्त्वं कारणात्मना एव इतः परं पुनः सः स्वाभिप्रायं प्रकटयति ननु शब्दादिहीनं ब्रह्म जगतः कारणं समयो जातो वा अस्तु अस्तु तर्हि श्वः भवान् यदि विच्छेदं कृत्वा गच्छति चेत् गच्छतु